सभायै नमः। श्रोतृभ्यश्च वक्तृभ्यश्च सहवक्तृभ्यश्च सर्वेभ्यः नमांसि। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। श्रुतिषु नाम वेदेषु विज्ञानविषयः यः वर्तते सः विज्ञानविषयः लोकं प्रति बोधयितव्यः इति आशय इदं सम्मेलनं प्रचलति। विश्ववैदिकविज्ञानसम्मेलनम् इति अत्र द्वितीयं दिनमस्ति। द्वितीये दिने अत्र अस्मदीयानाम् अद्य अत्र प्यारलल सेशन इति वदामः, तत्र समानान्तरसत्राणि तत्र एकम् तत्र भवति। अत्र मया बहवः विषयाः मया वक्तव्याः अंशाः बहवः सन्ति, तथापि तत्र किञ्चिदिव वक्तव्यमिति आगतं। तथापि अत्र विद्वांसः सन्ति, वेदज्ञाः सन्ति इत्यतः किञ्चिदिव उत्साहः वर्तते। तत्र किञ्चित् पूर्वं पीठिकाम् उक्त्वा विषयं प्रस्तौमि। समेष्वपि वेदेषु ज्ञानं विज्ञानं च निहितं वर्तते इति सर्वेषां विदुषां निष्ठप्रचं मतम् इत्यत्र नास्ति सन्देहः। तथापि प्रत्यक्षेणानुमित्याव यस्तूपायो न बुध्यते येनं विदन्ति वेदेन तस्माद् वेदस्य वेदता इति अभियुक्तवचनरीत्या यत्र इन्द्रियैः तर्कादिना वा विषयाः न ज्ञायन्ते तत्रैव अतीन्द्रियार्थप्रमाणकानां वेदानाम् आवश्यकता नितान्तं भवति। किन्तु इदानीन्तने काले अतीन्द्रियार्थविषयकैः वेदैः इन्द्रियविषयान् उपस्थापयितुं प्रयत्नः क्रियते। अथवा विज्ञानजगति ये पदार्थाः जीवनार्थम् आविष्कृताः ते सर्वे वेदे सन्ति इति उद्घोषणा वा तदा तदा जायते। अत्र सर्वमस्ति इति वा सर्वं नास्ति इति वा उभयथापि सिद्धान्तितुं दुश्शकताम् अनुभवामः। यतः सर्वेषां वेदानां बह्व्यः शाखाः नष्टाः, अवशिष्टशाखास्वपि अधीतिबोधादीनाम् अभावेन ज्ञानं विज्ञानं वा प्रायः अक्षरमात्ररूपेण निविष्टं वर्तते। यद्यपि भाष्याः सन्ति अल्पीयांसः श्रोतारः, अतः श्रोतृषु सत्सु अस्माकम् उत्साहः भवति। यद्यपि भाष्याः सन्ति तथापि तेषाम् अध्ययनं बहुभिः अक्रियमाणं भाष्यानि यद्यपि भाष्याणि भवन्ति तथापि तेषाम् अध्ययनं बहुभिः अक्रियमाणत्वात् तथा वेदेषु एकैकस्याः शाखायाः अपि विस्तृतत्वात् अर्थाध्ययन अभावात् परम्परया ज्ञानस्य विच्छिन्नधारात्वात् बीजरूपेण विज्ञानविषयस्य प्रस्तुतत्वात् विशिष्य वेदानाम् अतीन्द्रियविषयख्यापनार्थत्वाच्च वेदे विज्ञानविषयकं सर्वमस्ति इति वा सर्वं नास्ति इति वा वक्तुं क्लेशः अनुभूयते। तथापि अत्र उपलक्षणत्वेन केचन विषयाः दिङ्मात्रेण विमृश्यन्ते। अनेन विमृष्टविषयाः एव सन्ति, अविमृष्टविषयाः न सन्ति इति सर्वथा न भावयेत्। अत्र अग्निहोत्रकर्मणः सर्वदेवतासम्बन्धित्वे सति अग्निहोत्रप्रशंसने गर्भाः अनश्नन्तः स्वतन्त्रभोजनम् अन्तरेणैव वर्धन्ते इति जीवविषयकविज्ञानं प्राणविषयकविज्ञानं सूच्यते अनेन वेदवाक्येन। तस्मात् गर्भा अनश्नन्तो वर्धन्ते इति। प्रकरणं तु अग्निहोत्रं कर्म किं दैवत्यम् इति प्रश्नः। वैश्वदेवं नाम बहुदैवत्यम् इति समाधानं। तत् कथम् इत्यत्र अग्निर्ज्योतिरिति समन्त्रकहोमेन इन्द्राग्न्योः प्रीतिः, तूष्णीं होमेन प्रजापतेः प्रीतिः, बर्हिषि लेपमार्जनेन वेद्यां लेपमार्जनेन च
ओषधि पितृदेवताकत्वं प्राशनेन गर्भाणां प्रीतिः आचमनेन मनुष्याणां प्रीतिः एवं एकेन अग्निहोत्रकर्मणा बहूनां प्रीतिः तृप्तिः अतः अग्निहोत्रं बहुदैवत्यम् इत्यर्थः। अत्र गर्भप्रीणनेन तेषां स्वयम् अप्राशनेनापि ते वर्धन्ते इति विचारः। सोमयागप्रकरणे सोमक्रयणीयहोमादौ जुह्वां हिरण्यप्रक्षेपेण विशिष्टं होमं विधत्ते श्रुतिः। ब्रह्मवादिनो वदन्ति कस्मात् सत्यात् अनस्थिकेन प्रजाः प्रवीयन्ते अस्थन्वतीर्जायन्ते इति। यद्धिरण्यं घृते वधाय जुहोति तस्मादनस्थिकेन प्रजाः प्रवीयन्ते अस्थन्वतीर्जायन्ते इति। अत्र अनस्थिकेन अस्थिरहितेन वीर्येण प्रजाः प्रवीयन्ते गर्भाः क्रियन्ते उत्पद्यन्ते इति। उत्पत्तिकाले तु अस्थियुक्ताः जायन्ते इति प्राणिनः शरीरोत्पत्तिविज्ञानं सूचितम्। अत्र वीर्यसदृशम् आज्यम् अस्थिसदृशं हिरण्यं तदिदं सादृश्यं निर्वोढुम् ईश्वरेण अस्थि निर्मीयते इत्यर्थः। वस्तुतः हिरण्यम् आज्यम् आपः अग्निः इमे सर्वे पदार्थाः परस्परसम्बद्धाः स्वतः पवित्राश्च। रजतादीनां लोहानां शुद्धये इतरपदार्थानाम् आवश्यकता भवति, किन्तु सुवर्णस्य केवलम् अद्भिरेव शुद्धिः। अतः श्रुतिर्वदति तद्धिरण्यमभवत् तस्मादभ्यो हिरण्यं पुनन्ति इति। तस्मात् स्वतः शुद्धं हिरण्यं यदि कदाचित् अस्पृश्य स्पर्शनादिना शोधनीयं भवति तदापि जलेनैव शोधयन्ति, न तु कांस्यताम्रादेरिव भस्माम्लादिकम् अपेक्षन्ते इति। अत्र प्रकरणे तद्धिरण्यमभवत् इति मन्त्रम् उच्यते। हिरण्योत्पत्तिः अन्यत्र श्रूयते। आपो वरुणस्य पत्न्यः आसन् ता अग्निरभ्यध्यायत् ताः समभवत् तस्य रेतः परापतत् तद्धिरण्यमभवत् इति। अतः हिरण्यस्य पिता अग्निः मातरः आपः नाम जलाग्निसंयोगेन हिरण्योत्पत्तिः इति लोहविज्ञानमपि अनेन सूच्यते। अग्निः स्वयं पवित्रः आपः अपि स्वयं पवित्राः, अनयोः संयोगेन जातं हिरण्यं पवित्रतरम्। अत एव श्रुतिः अन्यत्र वदति पवित्रं वै हिरण्यम् इति। तथैव होतृमन्त्राणाम् उत्पत्तिकथनप्रसङ्गेन जगत्सृष्टिकथनकाले इदमुच्यते। इदं वा अग्नेनैव किञ्चनासीत् इत्यादिकं, नद्योरासीत् न पृथिवी इत्यादि वाक्यानि। तत्र सारः नामरूपरहितत्वेन असच्छब्दवाच्यं सदैव अवस्थितं परमात्मतत्त्वं स्वात्मनि अन्तर्हितप्राणिकर्म प्रेषितं सन्नामरूपाकारेण आविर्भवेयम् इति पर्यालोचनरूपं मनः अकुरुता। स्रष्टव्यपदार्थविशेषस्य विषयपर्यालोचनरूपतपसा प्रथमं धूमः, ततः अग्निः, एवं क्रमेण ज्योतिः, अर्चिः, मरीचयः, उल्बणज्वालाः, अभ्रम्, एतत् सर्वस्य संघातरूपम् अभ्रम् अजायत। एतावत्पर्यन्तं पूर्वकथनं। ततः तद्वस्तिमभिनत् स समुद्रोऽभवत् तस्मात् समुद्रस्य न पिबन्ति प्रजननमिव हि मन्यन्ते तस्मात् पशोर्जायमानादापः पुरस्ताद्यन्ति इति। यदेतत् समुद्रपर्यन्तस्य वस्तुनः स्रष्टुः परमात्मनः रूपं तत् बस्तिस्थानीयमासीत् तस्य भेदम् अकरोत्। स च प्रभिन्नः बस्तिगतः जलसङ्घः समुद्ररूपेण प्रादुरभूत्। यस्मादेवम् अतः समुद्रस्य जलं प्रजननमिव गर्भाशयगतम् उदकमिव अस्पृश्यं मन्यन्ते। तस्मात् शिष्टाः समुद्रस्य जलं न पिबन्ति। अत एव यस्मात् प्रजनने गर्भाशये जलं यदस्ति तस्मात् लोके जायमानात् पशोः जननात् पूर्वम् आपः एव पूर्वं निर्गच्छन्ति इति विज्ञानम् अत्र सूच्यते। दर्शपूर्णमासेष्टिप्रकरणे पुरोडाशप्रकरणे पुरोडाशस्य आच्छादनं विधास्यन्ति श्रुतिरेवं ब्रवीति। मस्तिष्को वै पुरोडाशः तञ्यन्नाभिवासयेत् आविर्मस्तिष्कः स्यात् अभिवासयति तस्माद् गुहा मस्तिष्कः
इति। मस्तिष्कः शिरसि अवस्थितः मेधसः खण्डः। गुहा नाम गूढः आच्छादितः वर्तते इत्यर्थः। छादनयोग्यं द्रव्यं किम् इत्यत्र भस्मनाभिवासयति तस्मान् मापुंसेनास्ति छन्नम्। यस्मात् मेधस्थानीयः पुरोडाशः मांसस्थानीयेन भस्मना आच्छादितः तस्मात् लोकेपि अस्थिसंश्लिष्टं मेधः मांसेन छन्नं भवति इति। मस्तिष्को नाम अस्माकं मैण्ड् इति। तत् अस्थिसंश्लिष्टं मेधः मांसेन छन्नं भवति। पुरोडाशोपरि भस्मनः अध्यूहने साधनं तु एवं भवति। वेदेनाभिवासयति तस्मात् केशैः शिरश्छन्नम् इति। दर्भमुष्टि निर्मितः वेदिसम्मार्जन हेतुः वेदः। तस्मिन् वेदे दर्भाणां केशैः साम्यम् अस्त्येव। अत्र मस्तिष्कस्य आच्छादनं नास्ति चेत् मस्तिष्कः आवि स्यात्। अत एव मस्तिष्कः आच्छादितः इति शरीरविज्ञानं सूचितं। तथा अस्थिसंश्लिष्टं मेधः मांसेन छन्नम् अस्ति इति अपरा प्राणिविज्ञानसूचना लभ्यते। मेधः मांसेन अस्थिमेधो मांसैः युक्तः मस्तिष्कः कवचरूपशिरसा आच्छन्नः। शिरः अपि केशैः छन्नम् इति वेदः मस्तिष्कस्य बहुविध आवरणं भवति इति वैज्ञानिकांशं बोधयति। एवञ्च सोमयागे उपरवकरणकाले प्राणविषयकविज्ञानबोधकवाक्यानि नाना लभ्यन्ते। प्राणा उपरवाः हविर्धाने खायन्ते तस्मात् शीर्षन् प्राणाः तस्मादधस्तात् शीर्ष्णः प्राणाः सन्तृणत्ति तस्मात् सन्तृण्णान्तरतः प्राणाः न संभिनत्ति तस्मात् संभिन्नाः प्राणाः अपोवनयति तस्मादार्द्रान्तरतः प्राणाः बर्हिरवस्त्रणाति तस्माल्लोमशान्तरतः प्राणाः इति। अत्र प्रथमवाक्यस्य अर्थः उपरि विलानां श्रोत्रनासिकादि छिद्रगतप्राणस्थानीयत्वात् शिरस्थानीये हविर्धाने खननं युक्तम्। अर्थात् हविर्धानं यज्ञस्य शिरस्थानीयं तस्मिन् प्राणस्थानीयाः उपरवाः खायन्ते इत्यर्थः। अतः शिरसि श्रोत्रनासिकादिगतच्छिद्रेषु प्राणाः भवन्ति। द्वितीयवाक्यस्य अयमर्थः शिरसि ऊर्ध्वकपालात् अधः एव प्राणसञ्चारः भवति। नाम यथोच्यते प्राणसम्बद्धेन अनेन श्लोकेन हृदि प्राणो उदयपानः इत्यादिकं। तृतीयवाक्यस्य अयमाशयः प्राणापानचक्षुश्रोत्रादयः सर्वेपि प्राणाः शरीरस्य अभ्यन्तरे हृदि एकीभूय भवन्ति। अतः चतुर्णाम् उपरवाणां बिलानाम् अधस्तात् भूमौ एकीकरणं क्रियते। चतुर्थवाक्यस्य अयमभिप्रायः प्राणाः बहिः स्वस्वगोलकेषु तिष्ठन्तः एकीभावं नापद्यन्ते। अतः उपरि चतुर्णाम् उपरवबिलानाम् एकीभावं न कुर्यात् इत्यर्थः। पञ्चमवाक्यस्य अयमाशयः प्राणाः मुखनासिका चक्षुरादिगोलकेषु आर्द्रतया भवन्ति इत्यतः प्राणाः आर्द्राः। अतः उपरवबिलेषु अपः अवनयेत्। षष्ठवाक्यस्य अयमभिप्रायः यत्र यत्र प्राणाः अन्तः सञ्चरन्ति तत्र तत्र लोमशाः सूक्ष्मरोमयुताः भवन्ति। अतः उपरवबिलेषु बर्हिः अवस्तृणयात् इति भावः। बर्हिस्तु नासिका श्रोत्रादिषु लोमदर्शनम् अनुभवे अस्त्येव। इत्येवं प्राणविषयकविज्ञानं वेदेन सूक्ष्मरूपेण ज्ञाप्यते। सोमयागे सोमोन्मानप्रकरणे श्रूयते पशवो वै सोमः प्राणायत्वेत्युपनश्यति प्राणमेव पशुषु दधाति व्यानायत्वेत्यनुशृण्ठति व्यानमेव पशुषु दधाति तस्मात् स्वपन्तं प्राणान् जहति इति। अर्थात् पशुषु प्राणव्यानयोः स्थापितत्वात् स्वापे प्राणपरित्यागः न भवति इति भावः। अतः निद्रावस्थायां प्राणगमनं न भवति इति विज्ञानं लक्ष्यते। लोके प्रायः रुग्णाः रात्रौ प्राणान् त्यजन्ति चेत् समीपस्थाः मन्वते यत् निद्रायां देहम् अत्यजन्निति। किन्तु वेदः उद्घोषयति निद्रावस्थायां प्राणाः न गच्छन्ति इति। एवं शरीरविज्ञानं
दर्शपूर्णमासेष्ट्यां कपालोपधानप्रकरणे एवं श्रूयते एकमग्रे कपालमुपदधाति एकं वा अग्रे कपालं पुरुषस्य सम्भवति अथ द्वे अथ त्रीणि अथ चत्वारि अथ अष्टौ तस्मादष्टाकपालं पुरुषस्य शिरः इति। अत्र एकं वा अग्रे कपालं पुरुषस्य सम्भवति तस्मादष्टाकपालं पुरुषस्य शिरः इति वाक्यद्वयेन शरीरजीवशास्त्रविषयकविज्ञानं लक्ष्यते। अत्र आचार्यैः एवं विव्रियते गर्भे पुरुषस्य प्रथमं शिरोरूपम् अखण्डं कपालम् उत्पद्यते पश्चात् क्रमेण रेखाभिः अष्टधा भिद्यते इति। विषयोऽयं पुनरन्यत्र सोमे आतिथ्यष्टिप्रकरणे एवं श्रूयते तस्मान्नवधाशिरो विश्यूतम् इति। अत्र उच्यते यस्मादत्र कपालेषु नवसङ्ख्या तस्मात् दृष्टान्तभूतशिरोऽपि नवभिः कपालैः विशेषेण स्यूतम्। पूर्वोक्तेन तस्मादष्टाकपालं पुरुषस्य शिरः इत्यनेन अष्टानां कपालानां परस्परम् अष्टधा स्यूतिः ज्ञायते। ततः तत्समूहरूपस्य शिरसः अधस्तनेन कबन्धेन सह एकधा स्यूतिरिति नवकपालत्वमपि शिरसः ज्ञेयं भवति। एवं शिरसि अष्टौ भागाः अधस्तनेन कबन्धेन सह नवभागाः परस्परं स्यूताः वर्तन्ते इति अनेन वेदवाक्येन ज्ञायते। एवमेव अत्र ओषधिमूलविज्ञानमपि अत्र भवति। वेदेषु सर्वत्र अतीन्द्रियविषयं प्रतिपादयन्ति उत यज्ञविधिं विधास्यन्ति श्रुतिः लौकिकविषयमपि विज्ञानविषयमपि दृष्टान्तत्वेन ज्ञापयति। यथा दर्शपूर्णिमासेष्टप्रकरणे वेदिखननकाले वेदिर्देवेभ्यो निलायत ताञ्चतुरङ्गुलेन्वविन्दन् तस्माच्चतुरङ्गुलङ्ख्येया इति चतुरङ्गुलखननार्थम् आख्यायिकामुखेन विधिमुक्त्वा पुनरनूद्य दृष्टान्तं दर्शयति। चतुरङ्गुलङ्घनति चतुरङ्गुले ह्योषधयः प्रतिष्ठन्ति इति। अत्र ओषधि सस्यानां नाम फलपाकान्तसस्यानां मूलं चतुरङ्गुलपर्यन्तं भवति इति विज्ञानस्य बोधः भवति। एवमेव सस्यविज्ञानम् अत्र वृक्षसम्बद्धविज्ञानं सकलजगतः सूर्यस्य आधारकत्वं कालसम्बद्धविज्ञानं सूर्यसम्बद्धविज्ञानम् एवं रूपेण बहवः अंशाः वैज्ञानिकांशाः अत्र भवन्ति। तत्रापि सस्यसम्बद्धविषये किञ्चिदिव उक्त्वा मया विरम्यते। तत्र एको मन्त्रः पुष्पावतीः प्रसूवतीः फलिनीरफला उत अश्वा इव सजित्परीः वीरधः पारयिष्णवः इति। नाम अत्र ओषधिसस्यानि नानाविधविशेषणैः प्रशंस्यन्ते। पुष्पावतीः कानिचन ओषधिसस्यानि पुष्पमात्रावसायीनि तानि न फलन्ति। कानिचन ओषधिसस्यानि प्रसूवतीः पुष्पपूर्वकफलोत्पत्ति पर्यवसायीनि अपराः फलिनीः काश्चन ओषधयः पुष्पं विना केवलेन फलेन युक्ताः उत नाम अपि च अफलाः कश्चित् फलेन तद्धेतुना पुष्पेण च विरहिताः। कानिचन ओषधिसस्यानि वीरुधः लतारूपाणि अन्याः ओषधयः पारयिष्णवः फलपाकान्तत्वं परित्यज्य नाम बहुसंवत्सरावसानं प्राप्तुं शीलं यासान्ताः तथाविधाः बहुसंवत्सरजीविकाशीलाः इत्यर्थः। नागवल्ली मरीचवल्ली प्रभृतयः एताः सर्वाः ओषधयः यथा अश्वाः युद्धे शीघ्रं गत्वा जयशीलाः भवन्ति एवम् ओषधयोऽपि बह्व्यः सहोत्पन्नाः फलपर्यन्तलक्षणाः जयशीलाः भवन्ति। अत्र ओषधिसस्यानां नानाविधविज्ञानं सूचितम्। एवमेव बहवो मंत्राः सन्ति। तत्र उपलक्षणरूपेण एकः मन्त्रः प्रस्तुतः। अन्ते च मया उपसंहारवाक्यानि उक्त्वा विरमामि। एवमत्र श्रुतिषु प्राणादिविषयकविज्ञानपरामर्शः इत्यस्मिन् लेखे प्राणविज्ञानं स्वापे शरीरात् प्राणानाम् अगमनविचारः शरीर ओषधिमूलवृक्षसम्बद्धविज्ञानं तथा च गर्भाः स्वयं वर्धन्ते इत्यत्र कारणम् अपि च जगत् तत् समुद्रस्य सृष्टिः कथं जाता तत्र किमर्थं तत्र तत् जलम् एवं लवणरूपेण भवति इत्यादिकाः विषयाः मया प्रस्तुताः।
अत्र केषाञ्चन अंशानामेव चिन्तनं कृतम्। इमान् अंशान् अतिरिच्य बहवः विषयाः नक्षत्रविज्ञानं, कृषिविज्ञानम्, आयुर्विज्ञानम् इत्यादयः सन्त्येव। अत्र च अत्रोक्ताः अंशाः अन्यत्र बहुत्र स्थूलरूपेण सूक्ष्मरूपेण वा बोधिताः भवन्ति। एवञ्च अत्र ये विषयाः साधारणं प्रस्तुताः ते सर्वेपि तैत्तिरीयशाखोक्ताः। एकस्यां शाखायामेव अत्र उक्तान् अनुक्तांश्च बहून् अंशान् यदि वयं पश्यामः लभेम तर्हि किमुत अन्यत्र मन्त्रेषु ब्राह्मणेषु अनुब्राह्मणेषु गाथासु नाराशंसीषु पुराकल्पेषु इत्येवमादि विभागयुतेषु नैकशाखायुतेषु वेदेषु बहवः वैज्ञानिकांशाः लभ्यन्ते एव। वेदानां यः स्तरः वर्तते तं स्तरं वयम् आरोढुम् असमर्थाः भवामः। तथापि वेदेषु नाम श्रुतिषु विज्ञानविषयक अंशान् वयं कदाचित् चिन्तयामः। वेदाः सर्वविज्ञानमूलम् इत्युक्त्वा अहं विरमामि।